इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। विपक्षदलैः कृतकोलाहलकारणेन संसदः उभयोः सदनयोः कार्याचरणानि श्वः यावत् स्थगितानि। राष्ट्रपतिः द्रौपदी मुर्मुः ख्यापितवती यत् नवाचारेण आत्मनिर्भरतया च प्रेरितया भारतदेशस्य रक्षाक्षमतया विश्वस्य ध्यानं स्वं प्रति आकृष्टम्। रांचीनगरे झारखण्डमुक्तिमोर्चादलस्य नेता हेमन्तसोरेनः अद्य चतुर्थवारं मुख्यमन्त्रीपदाय शपथवचनं स्वीकृतवान्। 55तमः भारत अन्ताराष्ट्रिय चलच्चित्रमहोत्सवः अद्य गोवायां सम्पन्नतां प्राप्नोति। अपि च भारतीय पैराएथलेटिक् क्रीडिका रिन्चेन यूडोलः बहरीननगरे आयोजितायां प्रथमायां विश्व पैरा पूमसे ताइक्वांडो चैम्पियनशिप प्रतिस्पर्धायां कांस्यपदकं विजित्य ऐतिह्यं विरचितवती। अथ वार्ताः विस्तरेण। विपक्षदलैः कृतकोलाहलकारणेन संसदः उभयोः सदनयोः कार्याचरणानि श्वः यावत् स्थगितानि। अद्य प्रातः यदा लोकसभायां कार्याचरणं समारब्धं तदा कांग्रेस, समाजवादी पार्टी, डीएमके इत्येतेषां विपक्षिदलानां नेतारः प्रमुखं व्यवसायी समूहं विरुध्य उत्कोचस्य आरोपान् समेत्य अनेकेषु प्रसंगेषु कोलाहलं कृतवन्तः। प्रथमस्थगनस्य आनन्तर्यं यावत् 12 राज्यसभायाः कार्याचरणं समारभत तावत् विपक्षिदलानां भृशं कोलाहलं सदनमध्ये प्रचलितम्। राज्यसभायाः सभापतिः जगदीप धनखडः विपक्षिसदस्यैः स्वस्वस्थानं प्रत्यागमनाय आग्रहम् अपि कृतवान्। उक्तवान् च यत् सदनमिदं सार्थकचर्चायै मञ्चत्वेन कार्यं करोतीति। संसदीय कार्यमन्त्री किरेन रिजिजुः विपक्षदलैः कृतव्यवहारस्य निन्दां कृतवान्। प्रोक्तवान् च यत् कांग्रेसदलस्य अन्येषां च दलानां सदस्याः व्यर्थत्वेन कोलाहलस्य प्रयासं कुर्वन्ति, येन हि नवीनाः सदस्याः अपि स्वविषयस्थापनाय समर्थाः नैव भवन्तीति। हर एक बिल को उचित समय देकर के चर्चा करने का भी हम लोगों ने आग्रह किया और एक्सेप्ट भी किया। उसके बाद बाकी मुद्दे जो आने वाले हैं उसके लिए भी चर्चा का अलग अलग नियम बनाया हुआ है और अपना ही बनाया हुआ रूल को तोड़ करके कांग्रेस पार्टी और साथियों ने ये हंगामा करने का जो कोशिश किया है, मैं इसका निंदा करता हूँ। अत्रावधौ 24-द्विसहस्रतमवर्षस्य वक्फ संशोधन विधेयके संयुक्त संसदीय समित्याः अध्यक्षः जगदम्बिकापालः समित्याः प्रतिवेदनं प्रस्तोतुं समयं वर्धयित्वा आयव्ययप्रपत्रसत्रस्य अन्तिमं दिनं यावत् स्थापयितुं प्रस्तावं स्थापितवान्। इतः प्राक् साम्प्रतिके एव समये उपनिर्वाचने विजयप्राप्तकर्त्री प्रियंका गांधी वाड्रा इत्येषा रवीन्द्र वसन्तराव चव्हाणः च लोकसभायां सांसदरूपेण शपथवचनं स्वीकृतवन्तौ। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः ख्यापितवती यत् नवाचारेण आत्मनिर्भरतया च प्रेरितया भारतदेशस्य रक्षाक्षमतया विश्वस्य ध्यानं स्वं प्रति आकृष्टम्। तमिलनाडोः वेलिंगटन ऊटी इत्यत्र डिफेन्स सर्विसेज स्टाफ ट्रेनिंग इत्येतस्मिन् महाविद्यालये आयोजितम् एकं समारोहं सम्बोधयन्ती राष्ट्रपतिः न्यगादीत् यत् रक्षाबलेषु महिलानां सहभागिता देशाय गौरववः विषयो विद्यते। विश्वस्य बृहत्तमस्य उच्चस्थानस्य सियाचिन युद्धक्षेत्रस्य साम्प्रतिके एव समये सम्पन्नां यात्रां स्मरन्त्या अनया निगदितं यत् महिला सैनिकाः काठिन्यपरिस्थितिषु अपि प्रबलतया स्थिताः वर्तन्ते। अत्रावसरे राष्ट्रपतिः विभिन्नेभ्यः देशेभ्यः विशिष्टपाठ्यक्रमे भागं स्वीकुरुतां महिलाधिकारिणां प्रशंसाम् अपि कृतवती। राष्ट्रपतिः अत्रावधौ देशस्य रक्षणार्थं सैनिकानां परिवारान् अपि प्रशंसितवती। कार्यक्रमात् अस्मात् पूर्वं राष्ट्रपतिः महाविद्यालये प्रतिष्ठिते स्मारके पुष्पाञ्जलिम् अपि समर्पितवती। श्वः आदिवासी समुदायैः सह एषा वार्तां करिष्यति इति।
झारखण्ड मुक्ति मोर्चा दलस्य नेता हेमन्त सोरेनः अद्य चतुर्थवारं मुख्यमन्त्री पदाय शपथवचनं स्वीकृतवान्। अवधेयं वर्तते यत् संजाते झारखण्ड विधानसभा निर्वाचने झारखण्ड मुक्ति मोर्चा युतया इंडिया संयुत्या 81 विधानसभासनेषु 56 आसनानि विजितानि। राज्यपालः सन्तोष कुमार गंगवारः रांचीनगरे आयोजिते शपथग्रहण समारोहे हेमन्त सोरेनाय तस्य च मन्त्रिमण्डलाय शपथवचनं प्रदत्तवान्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। नीत्यायोगस्य सदस्यः डॉक्टर VK सारस्वतः केन्द्रप्रशासनस्य पञ्चामृत लक्ष्याणां विषये अवधानं दत्त्वा उक्तवान् च यत् एतेषां लक्ष्याणां प्राप्त्यर्थं प्रशासनं पूर्णतया प्रतिबद्धम् अस्ति। अयम् अद्य नवदेहलीनगरे शेपिंग फ्रेमवर्क्स टेक्नोलॉजी एंड स्ट्रेटेजिक पार्टनरशिप इति विषयस्य अन्तर्गतम् ऊर्जा संचय सम्मेलनस्य उद्घाटनसत्रं सम्बोधयन् आसीत्। श्री सारस्वतः अवदत् यत् ऊर्जा प्रसारणे परमाणुऊर्जा महत्वपूर्णां भूमिकां निर्वहति इति। श्री सारस्वतः इत्यपि अवदत् यत् पुनर्नवकरणीयोर्जा संस्थापितक्षमतायां भारतं वैश्विकरूपेण चतुर्थं, वायुर्जा क्षमतायां चतुर्थं, सौरोर्जा क्षमतायां पञ्चमं च स्थानं भजते। ऊर्जा संचय सम्मेलने नीतिनिर्मातारः, उद्योगप्रमुखाः, प्रौद्योगिकी आविष्कर्तारः, ऊर्जा संचय क्षेत्रस्य प्रमुखाः हितधारकाः च सहभागितां स्वीकरिष्यन्ति इति अस्मत् संवाददाता सूचितवान्। भारतं संयुक्तराष्ट्रसुरक्षापरिषदः विस्तारार्थं संयुक्तराष्ट्रस्य सदस्यराष्ट्राणां मध्ये समर्थनं निर्मातुम् अन्यैः परिष्कारोन्मुखैः राष्ट्रैः सह मिलित्वा कार्यं कुर्वदस्ति। यतो हि नवदिल्ल्याः समीपे संयुक्तराष्ट्रस्य सुरक्षापरिषदः स्थायि सदस्यं भवितुं सर्वाणि प्रमाणानि सन्ति यानि समकालिकीं वैश्विकसत्यतां प्रदर्शयन्ति इति। विदेशमन्त्री डॉ S जयशंकरः अद्य राज्यसभायाम् एकस्मिन् लिखितोत्तरे एतां वार्तां कथितवान्। असौ अकथयत् यत् प्रशासनं विस्तृतायां संयुक्तराष्ट्रसुरक्षापरिषदि स्थायि सदस्यतां प्राप्तुं सर्वोच्च प्राथमिकतां प्रददाति इति। असौ सबलं प्रतिपादितवान् यत् भारतं द्विपक्षीय बहुपक्षीय स्तरयोः अथ च संयुक्तराष्ट्रसुरक्षापरिषदः संशोधने प्रचल्यमानासु चर्चासु सम्मिलितम् अस्ति। 55तमः भारत अन्ताराष्ट्रिय चलच्चित्र महोत्सवः अद्य गोवायां सम्पन्नतां प्राप्नोति। एतस्मिन् समापन समारोहे भारतीय चलच्चित्र जगतः अनेके प्रतिष्ठिताः कलाकाराः सम्मिलिताः भवन्ति। अत्रावसरे सुविख्यातं गोल्डन पीकॉक पुरस्कारं समेत्य नैके पुरस्काराः प्रदास्यन्ते। पुरस्काराणां प्रतिस्पर्धायां भारतस्य 3 चलच्चित्राणि समेत्य 15 चलच्चित्राणि समाविष्टानि सन्ति। नवदिवसात्मके एतस्मिन् सम्मेलने विविधाः सांस्कृतिक संगीत कार्यक्रमाः आयोजिताः। नानाभाषाणां शैलीनाम् आहत्य 81,100 चलच्चित्राणि प्रदर्शितानि। भारतस्य PV सिन्धुः, मिराबा लुओंग मैस्नामः, आयुष शेट्टी च लखनऊनगरे सैयद मोदी अन्ताराष्ट्रिय बैडमिण्टन प्रतियोगितायाः एकल प्रतिस्पर्धानां प्रागुपान्त्यचक्रे समाविष्टवन्तः। केन्द्रशासितप्रदेशस्य लद्दाखस्य करगिलस्थानस्य भारतीया पैरा एथलीट क्रीडिका रिन्चेन यूडोलः बहरीननगरस्य मनामायाम् आयोजितायां प्रथमायां विश्व पैरा पूमसे ताइक्वांडो चैम्पियनशिप प्रतिस्पर्धायां कांस्यपदकं विजित्य ऐतिह्यं विरचितवती। प्रियाः श्रोतारः, संस्कृत जगता सम्बद्धैः विभिन्नैः क्रियाकलापैः संवलितस्य संस्कृत साप्ताहिकी इति विशिष्टकार्यक्रमस्य प्रसारणम् आकाशवाण्याः FM गोल्ड प्रवाहिकातः प्रत्येकस्मिन् रविवासरे मध्याह्ने 1:30 भविष्यति इति वार्ताः।